अश्वा अजायन्त एके चोभयादतः गावोः चिक्रे तस्मात् जात अजावयः यत्पुरुषं विदधः कदिदाव्यकल्पयन् मुखज्ञमस्य कौ बाहु कावूरूपादा उच्यते ब्राह्मणो संगतोऽसीत् बाहुराजन्न कृतः ऊरु तदिस्य यद्वैश्यः मध्यागं शूद्रो अजायत चन्द्रमा मनसोज्जातः चक्षुः सूर्यो अजायत मुखातिन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्य आसीदन्तरिक्षं श्रीष्णोद्योः समवर्तत त्वभ्यानि भूमिरिस्तोत्रात् तदा लोकागुम् अकल्पयन् वेदाहमेतं वरसंहातम् आदित्यवर्णं तमसस्तुवारे सर्वाणि रूपाणि विचित्तिधीरः नामानि कृत्वा अभिवदत्यदास्ते धाता पुरस्ता च मुदा जहान चक्रप्रविद्वान् वदिदस्ततस्तः तमेवं विद्वान् नमकह्यगपदे